दशशान्तयः। ॐ वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितमाविराविर्मयेधि वेदस्य माणिस्थश्रुतं मे मा प्रहासीरनेनाधीतेनाहोरात्रान् सन्दधाम्यृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवत्ववतु मामवतु वक्तारमवतु वक्तारम् ॐ आप्यायन्तु ममाङ्गानि वाक्प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोद निराकरणमस्त्वनिराकरणं मेऽस्तु तदात्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमो ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ शान्ति शान्ति शान्तिः। ॐ नमो वाचे या चोदिता या चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामामृषयो मन्त्रकृतो मन्त्रपतयः परा दुर्माहं ऋषीन् मन्त्रकृतो शर्म मेद्यः शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानो मृत्योर्मापातं प्राणापानो मामाहासिष्टं मधुमनिष्ये मधुजनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ शन्नो वातः पवतां मातरिश्वा शन्नस्तपतो सूर्यः अहानेशं भवन्तो नश्यगं रात्रिः प्रतिधीयताम् शमुशानो व्युच्छतु शमादित्य उदेतु नः शिवा नश्यन्तमा भव सुम्रूढीका सरस्वती
मा ते व्योम सन्दृशि इडायैवास्त्वसि वास्तु मत्वास्तु मन्तो भूयास्म मा वास्तोऽथ छिस्म ह्यवास्तुस भूयाद्योऽस्मान् द्वेष्टेयं च वयं द्विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्म मा प्रतिष्ठाया श्चित्स्मह्य प्रतिष्ठस्स भूयाद्योऽस्मान् द्वेष्टेयं च वयं द्विष्मः आवातवाहि भेषजं विवातवाहि यद्रपः त्वगं हि विश्वभेषजो देवानां दूत ईयसे द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातो परान्यो वातो यद्रपः यददो वातते गृहे मृतस्य निधिरहितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो महावहवात आवातु भेषजम् शम्भुर्मयो भूर्नो हृदे प्रण आयुगं शीतारिशत इन्द्रस्य गृहोऽसि तन्त्वा प्रपद्ये स गोसाश्वः सह यन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुं प्रपद्ये नार्तां देवतां प्रपद्येष्मानक्मा खणं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षं ऊर्वन्तरं बृहदग्नयः पर्वताश्च ययावातः स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसानि प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहासिष्टं मयि मेधा मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु द्युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः कया नश्चित्र आभुवदूती सदा वृधः सखा कया शचेष्ठया वृता कस्त्वा सत्यो मदानामगंहिष्ठो मत्सन्धसः दृढाचिदारुजे वसु अभीषूणोस्सखीनामविता जरितॄणां शतं भवास्यूतिभिः वयस्सु पर्णा उपसेदुरिन्द्रं प्रियमेधारुषयो नाधमानाः अपध्वान्तमूर्णुहि पूर्धी चक्षुर्मुग्धस्मा निधयेव बद्धान् शन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याणां शयन्तीश्चर्षणीनाम् अपो याचामि भेषजम् सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूया सूर्यो स्मान् द्वेष्टेयं च वयं द्विष्मः आपोहिष्ठा
हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगं शमयतु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं शुचगं शमयतु द्यौः शान्ता सदित्येन शान्ता सा मे शान्ता शुचगं शमयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिश्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्ति वनस्पतयः शान्तिर्गौः शान्ति प्रजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः एह श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनुत्तिष्ठन्तु मामकं ह्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहासिषुः उदायुषा स्वायुषो दोषधीनागं रसेनोत्पर्जन्यस्य शुष्मेणो दस्थाममृतागुं अनु तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदशतं जीवेम शरदशतं नन्दाम शरदशतं मोदाम शरदशतं भवाम शरदशतगं शृण्वाम शरदशतं प्रब्रवाम शरदशतमजितास्याम शरदशतं जोक्च सूर्यदृशे दृशे य उदगान्महतोर्णवाद्विभ्राजमानः शरीरस्य मध्यात् समावृषभो लोहिताक्षसूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोत्तन्यसि ब्रह्मण आणिस्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा मही धारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवीगं सदेवां यदहं वेद तदहं धारयाणि विस्रसत मेधामनीषे मा विशतागं समीचीभूतस्य भव्यस्यावरुध्यै सर्वमायुरयाणि आभिर्गीर्भिर्यजतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो मही गोत्रारुजासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावादिष्म तन्नो माहासीत ॐ शान्ति शान्ति शान्तिः ॐ सन्त्वा सिञ्चामि यजुषा प्रजामायुर्धनं च
ॐ शान्ति शान्ति शान्तिः। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णोरुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु त्वद्वक्तारमवतु अवतु मामवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदेः शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ श्री सीतारामचन्द्रार्पणमस्तु।